उवाच पार्थ पश्येतान् समवेतान् करोति तत्र पश्य स्थितान् पार्थ पितॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् श्रुतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धो नमस्कृतान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णाय समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संशते हस्तात् त्वक्चैव परिदह्यते न शक्नोमि व्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमावे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द।